नमोत भगवत अर्हति समुद्ध भगवतो भगवत अर्हत सम्मुद सीशो भगवान सम्पन्नो सुगतो लोकविदु अनूतरो उरी सदं मसारति सत्था देवमनुषणम् बुद्धो भगवती सखातो भगवता धर्मो अकालिको यही यहि पचतं वेरितवो मियो भीति सुपटिपन्नो भगवतो सावकशोकर्म नो भगवतो सावकसङ्ो स्वामी भगवतो सावकसङ्घो स्वामीचि भगवतो सावक सम्भो धीलं स तारि पुरुष युगारि भगवतो सावक nyamata kusale nang yantang santang padang api samecha sako ujuca sujuca suwajuca samputu hati mani santu sako ca apa kauti सन्तिन्द्रियो च निपको च अपगप्पोकुलेष्वनुनगितो न चङ्कुदं समाचरे किञ्चिनोखिनो वा खेमिनो हन्तु भवन्तु सुखिता ये किञ्चित् पाणभूतशीतसा वा इष्ठा वाय महान्ता वा मध्यमा रसकानुकथुल्ला इष्ठा वायेव दूरे वसन्ती अविदूरे भूता वा सम्भवे वा सर्वे सत्ता भवन्तु सुखितत्ता न कब्रूपरं निकूपे तं नापि मह्येतकिनं किञ्चि य रोशनापटिकसंज्ञानाय मय्य स दुःखिविञ्चेय माताय तानि अङ्कूतम् आयुषा एकपूत्रमनुर

विनाश एतेन स च भजेन सयमङ्गलन्ति निुखा भयपता च निभया शोकपता च निशोका हुन्तु सभेऽपि पाणिनो एतावता च मेहि सपदं पुण्यसम्पदम् सफले देवानुमोदन्तु सर्वसम्पत्ति सिद्ध्या ताणं ददन्तु श्रद्धायं शिलं रक्षन्तु सर्वदा भावनाभिरता हुन्तु गच्छन्तु देवता सफले बुद्धा बलपतापचकाणं च यङ्गलं रहन्तारं च तेजेन न्दामिगा महेन्द्रिका उञ्जन्तं वा चिरं रक्षन्तु आगा चा च भूमठा देवानागामहेन्द्रिका उञ्जन्तं अनुमोदित्वा चिरं रक्षन्तु आकाचटता च भूमट्टा देवनागा महिन्दिका पुञ्यं तं अनुमोदित्वा चिरं रक्षन्तु धम्मदेशे तियो विवाजन्तु सब रोगो विनाशतु माते भवंतं अंतरायोन सुखी दिखायको भव अभिवादन शीले

Allah, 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 संकार तुक्ताति न पयाय पचति अधेन विन्दि तुके समग्र युद्धिया सबे संपारताति यता पयाय पच

एति मरणंते पक् पातु आदि सते कथा पञ्चांश सतेवन्ना बाही रत को पतवा मरा मौरन धने साभि वरमाने अवक्तनपी येतेन सत्यवक्त्रेण सोपति रत्नं सयं येतेन सत्यवक्त्रेण भवसुते सपदा येतेन सत्य

अनि चावत संहारा उपादवयधमिनो उपधित्वा निरुच्छन्ति एष उपसमो अनि च वत संहारा निरुच्छन्ति एषम्

पुष्पा है, आम्ही है, ती पुस्तकापण येथील आपण आहे व더니 aniversa गावामध्ये आम्ही नमंग ये आम्ही आता रोड नाही आता रोड नाही